श्रीनारायण हृदय स्तोत्रम् ध्यानम् उद्दद्दादित्य संगाक्षम् पीतवास समुच्यतम् शंख चक्र गदा पाणिम् ध्याये लक्ष्मीपतिं हरिम्। ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योति रात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षन् नारायण नमोस्तुते। नारायणाद् विद्धिर्जातो जातो नारायणात् शिवः जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणं तेजस् चन्द्रो नारायणं महः वहिर्नारायणः साक्षन् नारायण नमोस्तुते। नारायण उपास्यः स्याद् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोस्तुते। नारायणत्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं नानो पाषाणमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सेव सर्वार्थकारिणी। त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं। यावत् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनां महमेकाज्ञो दयालूनां त्वमग्रणी दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये। त्वयाप्यहं न सृष्टश्चेन्न स्यात् तव दयालुता आमयो वा न सृष्टश्चेत् दोषधस्य वृथोदयः। पापसङ्घ परिक्रान्त पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगतीतले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकस्तोत्रं यदि चेत्तद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुधयति सर्वतः। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयङ्कं स्तोत्रं तथा नारायणात्मकं जपेद् यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुनः लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदं जपेत् पुनर्नारायणं हृदं सम्पुष्टीकरणं जपेत्। एवं मध्ये द्विवारेव जपे लक्ष्मीहृदं हि तत् लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यात् ते तत् संकलितं शुभं स सर्वं काममवाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् उक्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः। यत्र एतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालन्नाशेत् सदा। लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ तु
पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्ववित् नारायण हृदं नित्यं नारायण नमोऽस्तुते। श्रीनारायण हृदय स्तोत्रम् ध्यानम् उद्दद्दादित्य संगाक्षं पीतवास समुच्यतं शंख चक्र गदा पाणिं ध्याये लक्ष्मीपतिं हरिं। ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योति रात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षन् नारायण नमोऽस्तुते। नारायणाद्विर्धिर्जातो जातो नारायणात् शिवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणं तेजस् चन्द्रो नारायणं महः वहिर्नारायणः साक्षन् नारायण नमोऽस्तुते। नारायण उपास्यः स्याद् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोऽस्तुते। नारायणत्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं नानो पाषाणमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सेव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिद्दिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनां महमेकाज्ञो दयालूनां त्वमग्रणी दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाप्यहं न सृष्टश्चेन्न स्यात् तव दयालुता आमयो वा न सृष्टश्चेत् दोषधस्य वृथोदयः। पापसंघ परिक्रान्त पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगतीतले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या च गुरुस्त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकस्तोत्रं यदि चेत्तद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुधयति सर्वतः। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयङ्कं स्तोत्रं तथा नारायणात्मकं जपेद् यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुनः लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदं जपेत् पुनर्नारायणं हृदं सम्पुष्टीकरणं जपेत्। एवं मध्ये द्विवारेव जपे लक्ष्मीहृदं हि तत् लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यात् ते तत् संकलितं शुभं स सर्वं काममवाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् उक्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन
गोपयेत साधयेत् सुधीः। यत्रेतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालन्नाशेत् सदा। लक्ष्मी हृदय प्रोक्तेन विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनाल्लोके धन्यो भवति तत्त्ववित् नारायण हृदं नित्यं नारायण नमोस्तुते। श्री नारायण हृदय स्तोत्रम ध्यानम उद्दद्दादित्य संगाक्षम पीतवास समुच्यतम शंख चक्र गदा पाणिम ध्याये लक्ष्मीपतिं हरिम। ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योति रात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षन् नारायण नमोस्तुते। नारायणाद्विर्धिर्जातो जातो नारायणात् शिवः जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणं तेजस् चन्द्रो नारायणं महः वहिर्नारायणः साक्षन् नारायण नमोस्तुते। नारायण उपास्यः स्याद् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोस्तुते। नारायणत्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं नानो पाषाणमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सेव सर्वार्थकारिणी। त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं। यावत् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिद्दिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनां महमेकाज्ञो दयालूनां त्वमग्रणी दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये। त्वयाप्यहं न सृष्टश्चेन् न स्यात् तव दयालुता आमयो वा न सृष्टश्चेत् दोषधस्य वृथोदयः। पापसङ्घ परिक्रान्त पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगति तले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या च गुरुस्त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुया नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकस्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुधयति सर्वतः। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयङ्कं स्तोत्रं तथा नारायणात्मकं जपेद् यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुनः लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदं जपेत् पुनर्नारायणं हृदं सम्पुष्टीकरणं जपेत्। एवं मध्ये द्विवारेव जपे लक्ष्मीहृदं हि तत् लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं
तद्वज्जपादिकं कुर्यात् ते तत् संकलितं शुभं स सर्वं काममवाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् उक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत साधयेत् सुधीः यत्र एतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालन्नाशेत् सदा लक्ष्मी हृदय प्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्ववित् नारायण हृदं नित्यं नारायण नमोऽस्तुते। श्रीनारायण हृदय स्तोत्रम् ध्यानम् उद्दद्दादित्य संगाक्षं पीतवास समुच्यतं शंखचक्र गदापाणिं ध्याये लक्ष्मीपतिं हरिं ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योति रात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षन् नारायण नमोऽस्तुते। नारायणाद्विर्धिर्जातो जातो नारायणात् शिवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणं तेजस् चन्द्रो नारायणं महः वहिर्नारायणः साक्षन् नारायण नमोऽस्तुते। नारायण उपास्यः स्याद् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोऽस्तुते। नारायणत्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं नानो पाषाणमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सेव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो पापिनां महमेकाज्ञो दयालूनां त्वमग्रणी दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाप्यहं न सृष्टश्चेन् न स्यात् तव दयालुता आमयो वा न सृष्टश्चेत् दोषधस्य व्रथोदयः पापसङ्घ परिक्रान्त पापात्मा पापरूपधृक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव त्वमेव सर्वं मम देव देव प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकस्तोत्रं यदि चेत्तद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुधयति सर्वतः एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयङ्कं स्तोत्रं तथा नारायणात्मकं जपेद् यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जपत्वा ततः पुनः लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः
पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदं जपेत् पुनर्नारायणं हृदं सम्पुष्टीकरणं जपेत् एवं मध्ये द्विवारेव जपे लक्ष्मीहृदं हि तत् लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यात् ते तत् संकलितं शुभं स सर्वं काममवाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् उक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत साधयेत् सुधीः यत्र एतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचाश्च वेतालन्नाशेत् सदा लक्ष्मीहृदय प्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्ववित् नारायण हृदं नित्यं नारायण नमोऽस्तु ते।